एम्दो दशकम् एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्म ब्रह्मा भूयस्त्वत्त एवाप्यवेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमित्यान्यहानि तावन्मिताचरजनिर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहुर्मुखकृत्यतुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषाञ्च परायुषान्तु सुप्तप्रबोधनसमास्ति तदापि सृष्टिः पञ्चाशदब्दमधुना स्ववयोर्धरूपम् एकं परार्धमतिवृत्य हि वर्तते सौ तत्रान्त्यरातिजनितान् कथयामि भूमन् पश्चाद्दिनावतरेण च भवद्विलासान् दिनावसानेत सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलिल्ये जगन्ति च चत्वं जगन्ति च त्वजठरं समीयुः तदेतं तमेकार्णवमासविश्वम् तवैव वेशे फणिराजिशेषे जलैकशेषे भुवने श्मशेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा काल्याकशक्तिं प्रलयावसाने प्रबोधयेत्यादिशताकिलादौ त्वया प्रसुप्तं परिसुप्तशक्ति व्रजेन तत्राखिल जीवदाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्ति प्रथमः प्रबुद्धा प्राबोधयस्त्वां किल विश्वासनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तः स्थितेषु विश्वेषु ददाथ दृष्टिम् ततस्त्वदीया दैनाभिरन्द्रा दुदञ्चितं किञ्चन दिव्यपद्मं निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्